सर्वेभ्यो नमस्काराः। वागार्थाविव सम्पृक्तौ वागार्थ प्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। सादरं नमस्काराः। उत्तर प्रदेश संस्कृत संस्थानं निरन्तरं निखिले अपि उत्तर प्रदेशे संस्कृतस्य ध्वजं समुन्नेतुं विविधाः योजनाः सञ्चालयति। तासु अन्यतमा काचित् विशिष्टा ऑनलाइन प्रशिक्षण पाठ्यक्रम निर्माण योजना तस्याः एव अंतर्गतानाम् अप्रैल मासीय कक्षाणां माध्यमेन आयोज्यते प्रेरणा सत्रम् इदम्। सत्रे अस्मिन् भवतां भवतीनां च हार्दं स्वागतम् अभिनन्दनं च करोमि। अद्य अस्माकं सौभाग्यं वर्तते यत् संस्कृतस्य परम विद्वांसाः अस्मद्मध्ये समागताः सन्ति। ओम प्रकाश द्विवेदी महाभागाः एते महाभागाः नवदेहल्यां स्थिते केंद्रीय संस्कृत विश्वविद्यालये भाषा शिक्षक रूपेण पदम् अलङ्कुर्वाणाः सन्ति। महोदयानाम् अहम् उत्तर प्रदेश संस्कृत संस्थान पक्षतः हार्दं स्वागतम् अभिनन्दनं च करोमि। यथा वयं जानीमः एव वयं कस्यचित् कार्यक्रमस्य शुभारम्भं देवस्य नाम स्मरणम् एव कुर्मः। अतः अस्य कार्यक्रमस्य शुभारम्भः सरस्वती वन्दनया भविष्यति। अतः अहं सरस्वती वन्दनायै गुरुकुल छात्रान् आह्वयामि आगत्य सरस्वती वन्दनां प्रस्तुवन्तु इति। धन्यवादाः। इदानीम् अग्रे अहम् अंजलि भगिनीम् आह्वयामि भवती आगत्य संस्थान गीतिकां प्रस्तौतु इति। अंजलि भगिनी। नमो नमः। संस्थान गीतिका। श्रुति सार भार विचार हारम ग्राहय प्रतिपलमलम निज संस्कृतिं जनमोहिनीं संवर्धयत् कविकुलकलम् ऋषिमुनि महापुरुषादि भूषित संस्कृतं जनयत् श्रुतं संस्थान में तज्जयतु भुवि उत्तर प्रदेश जमद्भुतम् वसुधादि कवि कमनीय रचना सारकं गुणिम
मन्दिरम् भवभूति पञ्चम वेद भारत भाव भावन चन्दिरम् कवि कालिदास कला कलापं दर्शयत् कवि संश्रितम् संस्थानमे तर्जयतु भुवि उत्तर प्रदेशजमद्भुतम् प्राकृत कवित्व विकासकं मृदुपालिकाव्य विभावकम् पुरुषार्थ पथ संसर्जकं प्रादेशिकं गुरुदर्शकम् भाषा प्रसारण धर्मलीनं लौकिकं बुधभावितं संस्थानमे तर्जयतु भुवि उत्तर प्रदेशजमद्भुतम् योग प्रयोग पुरोहिता दिसुराष्ट्र वैभव रक्षकम् नेत्रानिमीलित चक्षुषा धृतमेव नेत्र विमोचकम् साहित्य दर्शक मूलभित्ति नवीन कवि गुण शोधकम् संस्थानमे तर्जयतु भुवि उत्तर प्रदेश जमद्भुतम् संस्थानमे तर्जयतु भुवि उत्तर प्रदेश जमद्भुतम्। धन्यवाद। धन्यवादः भगिनी। सुमधुरं संस्थानगीतिकां श्रावत्वत्यै भगिन्यै साधुवादाः। अस्तु, अस्मिन्नेव क्रमे अहं प्रणतिभावं व्याहरामः सादरं शुभवन्दनम् इति अतिथीनां स्वागतं कर्तुं स्वागतगीत माध्यमेन अहं जया सिंह भगिनीम् आह्वयामि आगत्य भवती स्वागतगीतं प्रस्तौतु इति। नमो नमः। महामहनीय मेधाविन् त्वदीयं स्वागतं कुर्मः। महामहनीय मेधाविन् त्वदीयं स्वागतं कुर्मः। गुरो गिर्वाड भाषाया त्वदीयं स्वागतं कुर्मः। दिनमनो धन्यतममेतद् इयं मङ्गलमयी वेला। दिनमनो धन्यतममेतत् इयं मङ्गलमयी वेला। वयं यद् बालिका एता त्वदीयं स्वागतं कुर्मः। महामहनीय मेधाविन् त्वदीयं स्वागतं कुर्मः। न काचिद् भावना भक्ति न काचिद् साधना शक्ति न काचित् भावना भक्ति न काचित् साधना शक्ति। परम श्रद्धा सुमांजलिभिः त्वदीयं स्वागतं कुर्मः। महामहनीय मेधाविन् त्वदीयं स्वागतं कुर्मः। किमधिकं ब्रूमः
स्वागतं कुर्मः महामहनीय मेधाविन् त्वदीयं स्वागतं कुर्मः गुरो गिर्वाणभासाया त्वदीयं स्वागतं कुर्मः त्वदीयं स्वागतं कुर्मः। धन्यवादाः भगिन्यै, साधुवादाः च। अस्मिन् क्रमे समागतानां वाचिक स्वागतं कर्तुम् उत्तर प्रदेश संस्कृत संस्थानस्य प्रशिक्षिका श्रीमती अनीता वर्मा महोदयां सादरं प्रार्थयामि यत् आगतानाम् अतिथीनां वाचिक स्वागतं कुर्वन्तु इति। अनीता वर्मा भगिनी। धन्यवाद भगिनी। स्वागत भाषणाय आहूताः। नमस्तस्मै गणेशाय यत् कण्ठाः पुष्करायते मन्दाभोगघनध्वानो नीलकण्ठश्च ताण्डवे। उत्तर प्रदेश संस्कृत संस्थानाधीना संचाल्यमानायाम् ऑनलाइन वाग् व्यवहार संस्कृत संभाषण योजनायाः प्रेरणासत्रे अस्मिन् भवतां समेषां करयुगलेन हार्दं स्वागतम्। यद्यपि भवद्भिः ज्ञायते एव प्रत्येकस्यां 20 दिनात्मिकायाम् अस्यां कक्षायां प्रेरणासत्रम् एकवारम् अवश्यमेव आयोज्यते। तस्मिन्नेव क्रमे अद्य अस्माकम् अतिथिभ्यः प्रेरयितुं श्रीमान् ओम प्रकाश द्विवेदी महोदयाः समागतो अस्ति। सम्प्रति अयं महोदयाः केन्द्रीय संस्कृत विश्वविद्यालय नवदेहली द्वारा संचालिते मंदसौर विश्वविद्यालय इंदौर नगरे स्थापिते संस्कृत वाग्व्यवहार कार्यशालायाः प्रशिक्षकत्वेन दायित्वं निर्वहति। अयं महोदयाः 25 वर्षेभ्यः संस्कृतभारत्याः कार्यकर्तृरूपेण अपि दायित्वं निर्वहति। महोदयैः गतेभ्यः वर्षेभ्यः शताधिक सम्भाषणशिबिराणि चालितानि। कुशलकार्यकर्तृरूपेण नैकवारं संस्कृतभारत्याः अखिल भारतीय संगठनमन्त्रिणां सम्मानमपि लब्धम्। अहम् एषां महोदयाम् अस्मिन् प्रेरणासत्रे हार्दं स्वागतम् अभिनन्दनं च व्याहरामि। सत्रस्य प्रेरणादायकाः अस्मत्संरक्षकाणां मान्यनिदेशकानां श्रीमतां विनय श्रीवास्तवानां हार्दं अभिनन्दनं च करोमि। संस्थानस्य समग्र संभाषणयोजनायाः पर्यवेक्षकाणां श्रीमतां भगवान सिंह चौहान महोदयानां प्रशिक्षणप्रमुखाः श्रीमतां सुधीष्ट कुमार मिश्र वर्याणां योजनासमन्वयकाः श्रीमतां धीरज मैथाणी दिव्यरंजन सुश्री राधा शर्मा इत्यतेषां वर्याणां हार्दं स्वागतम् अभिनन्दनं च व्याहरामि। सहैव सत्रसञ्चालने पदे पदे संलग्नाः पूजा वाजपेयी, विष्णु पाठक, मीना कुमारी, महेंद्र मिश्र मित्राणां च स्वागतं करोमि। संस्कृतभाषायाः महत्त्वं न केवलं भारतीयैरेव अपि पाश्चात्यैरपि अङ्गीक्रियते। विश्वस्य प्राचीनतमायाः वर्तते संस्कृते सभ्यतायाश्च अवगमनाय संस्कृतमेवैकं साधनं वर्तते।
संस्कृताध्ययनस्य प्रयोजनानि विचिन्त्यन्ते तर्हि सुकरम् एतद् वक्तुं यत् संस्कृतभाषैव आत्मज्योतिप्रदा आचार्यशास्त्रशिक्षिका जीवनोन्नतिकारिणी। तदर्थं संस्कृतस्य प्रचारप्रसाराय उत्तरप्रदेशसंस्कृतसंस्थानस्य स्थापना डिसेम्बर् मासस्य 31 दिनाङ्के षड्सप्तत्युत्तरैकोनविंशतितमे वर्षे अभवत्। तदारभ्य संस्थानं संस्कृतस्य प्रचारप्रसारार्थं बहुविधानि कार्याणि करोति, यथा संस्थानेन ज्योतिषप्रशिक्षणं, योगप्रशिक्षणं, पौरोहित्यप्रशिक्षणं च सञ्चाल्यते। ये सिविल् सेवाया परीक्षायां संस्कृतं वैकल्पिकरूपेण स्वीकुर्वन्ति तेषां कृते निःशुल्क कोचिङ्ग् अत्र दीयते। संस्कृतनाट्यप्रशिक्षणमपि प्रचलति। विविधपुस्तकानां पत्रिकाणां च प्रकाशनमपि संस्थानेन क्रियते। एतेषु कार्येषु एव निःशुल्कसंस्कृतसम्भाषणकक्षा अपि संस्थानेन एव सञ्चाल्यन्ते, यत्र विभिन्नेभ्यः स्थानेभ्यः पञ्जीकृतछात्राः पठितुम् आगच्छन्ति। अस्मिन् मासे प्रायशः प्रथम-द्वितीयस्तरीयाः कक्षाः सन्ति। अन्येऽपि सह सम्पर्कं स्थापयित्वा एतासु सर्वासु योजनासु संस्कृतसम्भाषणयोजनायां च प्रतिभागं कर्तुं शक्नुवन्ति। अतः अस्माभिः मिलित्वा संस्कृतप्रचारप्रसाराः करणीयाः। एतादृशाः योजनाः अग्रे अपि निरन्तररूपेण चलेयुः, एतद् अस्माकम् एव दायित्वं। जयतु संस्कृतं, वदतु संस्कृतम्। धन्यवादाः भगिन्यै, भूरिशः धन्यवादाः। सुरससुबोधा विश्वमनोज्ञा ललिता हृद्या रमणीया अमृतवाणी संस्कृतभाषा नैवा क्लिष्टा न च कठिना। अस्मिन्नेव क्रमे अहं श्लोकवाचनाय वैभवी दुबे आह्वयामि, आगत्य श्लोकवाचनं कुर्वन्तु इति। न रूपमस्ये हतथोपलभ्यते नान्तो न चादिर् न च सम्प्रतिष्ठा अश्वत्थमेनं सुविरूढमूलम् अशङ्गशस्त्रेण द्रोणेन छित्त्वा अशङ्गशस्त्रेण द्रोणेन छित्त्वा। धन्यवादः। धन्यवादाः भगिन्यै, भूरिशः धन्यवादाः। सुमधुरं श्लोकवाचनं भवती कृतवती, धन्यवादाः। अस्मिन्नेव क्रमे इदानीं यथा वयं कुत्रचित् गच्छामः चेत् सर्वप्रथमम् अस्माकं परस्परं संवादः भवति। तर्हि संवादः वयं यत्र निवसामः, यस्मिन् प्रदेशे निवसामः, तत्र तया भाषया वयं सम्भाषणं कुर्मः। अत्र यदा आगच्छामः उत्तरप्रदेशसंस्कृतसंस्थाने, तदा अस्मिन् कार्यक्रमे वयं कया भाषया सम्भाषणं कुर्मः? संस्कृतभाषया। अस्माकं भाषा का? संस्कृतभाषा। अतः इदानीं परस्परं संवादकथनं संस्कृतभाषायां कर्तुम् आगच्छन्ति कविता, नीतू च। आगच्छतः भगिन्यौ। अहं
संगर्तम अस्मि। छात्र अये कष्टकिशोरः। ओ बालका अहम अत्र अस्मि। तव नाम किम् अस्ति? मम नाम संगणकः। अहम गृहे गृहे निवसामि। किं न जानामि? नहीं, किं न जानासि? नहीं, त्वम् अत्र विद्यालये निवससि। मम गृहे तु न निवससि। आम्, अधुना तव गृहे न निवसामि। यदा मया सह तव परिचयः भविष्यति तदा तव गृहे अपि भविष्यामि। सत्यं वदति? परिचयं विना गृहे प्रवेशे न भवितुम् अर्हति। भो संगणकः, तव पूर्णः परिचयः कः? तव परिचयः कः? तव परिचयः कः? ओ छात्रा, अलङ्कं कोलाहलेन शृणोतु। यूयं ध्यानं त्वा तृष्णी च भूत्वा श्रोतुम् इच्छत् तदा। श्रीमन् संगणक महोदय, वयं ध्यानेन श्रोष्यामः। सूचनानां संग्रह तासु व्यवस्था पुनः क्षिप्रमेव प्रदानम् एव मम कार्यम्। अतः सर्वत्र अहम् अस्मि। अहं विद्यालयस्य परीक्षाकाले अंकपत्र निर्माणे प्रमाणपत्र निर्माणे च योगदानं कर्तुं समर्थः अस्मि। अहम् अन्तर्जाले माध्यमेन इंटरनेट माध्यमेन सूचनाप्रवर्तनं करोमि। संगणक इंटरनेट माध्यमेन किं भवति? अंतर अन्तर्जाल माध्यमेन विश्वम् एकनीडं भवति। गृहे एव रेलयानस्य वायुयानस्य आरक्षणं वस्तुना किं किं न भवति। क्षणे नैव सूचना आयाति याति च। अहो, अद्भुत! अयम् अन्तर्जाल व्यवस्था। सङ्गणकस्त्वं नूनं तव सुविकासा। यत्र तत्र सर्वत्र दृश्यते अहर्निशमितविलासा। धन्यवाद महोदय। अस्तु, इदानीम् अस्मिन् क्रमे अहं विपिन् महोदयम् आह्वयामि। आगच्छतु, एकं गीतं प्रस्तौतु। धन्यवादाः महोदय अवसरस्य कृते। मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं विपिन् जी वन्दे वीडियो। परमानन्दमाधवम्। महोदय, तदा अन्तर्जालीय समस्या भवितुम् अर्हति। मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरुवे नमः। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्परां वन्दे गुरुपरम्पराम्। नमः सर्वेभ्यः। भवतां सर्वेषां समक्षं मया एकं गीतम् उपस्थाप्यते। गीतस्य शीर्षक वर्तते भारतधरणीयं मामकजननीयम् इति गीतम्। भुवमवतीर्णा नाकस्पर्धिनी
भुवमवतीर्णा नाकस्पर्धिनि भारतधरणीयम् मामकजननीयम् मामकजननीयम् भुवमवतीर्णा नाकस्पर्धिनि भारतधरणीयम् मामकजननीयम् शिरसि हिमालय मुकुट विराजिता पादे जलधि जलेन परिप्लुता शिरसि हिमालय मुकुट विराजिता पादे जलधि जलेन परिप्लुता मध्ये गंगा परिसरपूता मध्ये गंगा परिसरपूता भारतधरणीयम् मामकजननीयम् मामकजननी भुवमवतीर्णा नाकस्पर्धिनि भारतधरणीयम् मामकजननीयम् काश्मीरेषु च वर्षति तुहीनं राजस्थाने प्रदहति पुलिनं काश्मीरेषु च वर्षति तुहीनं राजस्थाने प्रदहति पुलिनं मलयस्थाने वाति सुपवनः मलयस्थाने वाति सुपवनः भारतधरणीयम् मामकजननीयम् मामकजननीयम् भुवमवतीर्णा नाकस्पर्धिनि भारतधरणीयम् मामकजननीयम् नानाभाषे जनाश्रयदात्री विविधमतानां पोषणकर्त्री नानाभाषे जनाश्रयदात्री विविधमतानां पोषणकर्त्री नानातीर्थ क्षेत्र सवित्री नानातीर्थ क्षेत्र सवित्री भारतधरणीयम् मामकजननीयम् मामकजननीयम् भुवमवतीर्णा नाकस्पर्धिनि भारतधरणीयम् मामकजननीयम् पुण्यवतामिय मेव हिनाकः पुण्यजनानां रुद्रपिनाकः पुण्यवतामिय मेव हिनाकः पुण्यजनानां रुद्रपिनाकः पुण्यपराणाम् आश्रयलोकः
पुण्यपराणाम् आश्रयलोकः भारतधरणीयम् मामकजननीयम् मामकजननीयम् भूमवतीर्णा नाकस्पर्धिनी भुवमवतीर्णा नाकस्पर्धिनी भारतधरणीयम् मामकजननीयम् मामकजननीयम् भारतधरणीयम् मामकजननीयम्। धन्यवादः। सुमधुरं गीतवते भ्रात्रे सादरं धन्यवादं व्यवहरामि। अधुना सह समया आगता यस्य वयं प्रतीक्षाम् औत्सुकेन वयं कुर्वन्तः स्म। अहं नाधिकं विलम्ब्य संस्कृतस्य परम विद्वांसाः अस्मिन् मध्ये समागताः सन्ति। श्रीमन्ताः डॉक्टर ओम प्रकाश द्विवेदी महाभागाः। अहं महोदयं सादरं प्रार्थयामि यत् स्वमधुरवचोभिः अस्मान् अभिषिञ्चन्तु इति। ओम प्रकाश द्विवेदी महाभागाः। ध्वनिः श्रूयते? आं महोदय श्रूयते। एका अपरा ध्वनिः अपि आयाति ततः। वन्दे वाणी विनायकौ। यतो हि साम्प्रतम् अहं विद्ये विश्वविद्यालये, अत्र तु ध्वनयः भवन्त्येव, अतः तत्र अहं किमपि कर्तुं न पारयामि न अर्हामि वा, अतः अग्रे सरामि। सम्माननीयाः अस्माकं शिक्षकाः, शिक्षकेषु अनीता वर्मा वर्या, पूजा वाजपेयी वर्या, श्रीमान विश्व पाठक वर्या, मीना कुमारी वर्या, महेंद्र मिश्र वर्या, अपि च अस्माकं प्रिय छात्राः तथा च मनसा संपृष्टाः उत्तर प्रदेश संस्कृत संस्थानस्य अन्ये अधिकारिणः, निदेशकवर्याः, भवतां सर्वेषां कृते मम नमस्कारः। सादरं प्रणमाम्यहम्। साम्प्रतम् अस्मिन् जगति भारतं विहाय अस्मिन् जगति को वा न जानाति संस्कृत भाषायाः महत्त्वम्। एषा भाषा प्राचीना चेदपि आधुनिके यस्यां गहनं तत्त्वज्ञानम् अस्ति, तरुणं काव्यमपि अस्ति, या सरलतया अभ्यास योग्या परम श्रेष्ठ दर्शन युक्ता अस्ति। इत्युक्ते अस्य काव्यं यदस्ति तत् तरुणं काव्यमस्ति, सरलतया अभ्यास योग्यापि अस्ति, बोधगम्यः अपि अस्ति, अत्र परम श्रेष्ठ दर्शनमपि अस्ति। तां संस्कृत भाषाम् अधिकाधिकं जनाः पठेयुः। संस्कृत भाषायां तस्याः साहित्ये च अस्माकं समृद्धं रिक्तं जीवनस्य सर्वेण क्षेत्रेण सह युक्तं ज्ञानं च समाहितमस्ति।
एषा भाषा विपुलस्य साहित्य समूहस्य भारतीयस्य ज्ञानस्य विज्ञानस्य संस्कृत्याः संस्कारस्य दर्शनस्य मूल्यानां च अभिव्यक्तेः वाहिका अस्ति। यतो हि भारतीय संस्कृतेः संवाहिका संस्कृत भाषा अस्ति। अतः अत्र विषयः समुपस्थितः भवति यत् भारतीय ज्ञान परंपरा अस्ति विज्ञानस्य संस्कृत्याः संस्कारस्य दर्शनस्य मूल्यानां च अभिव्यक्तेः अस्ति। एषा अस्माकं प्राचीना संस्कृत भाषा। विश्वस्य प्राचीनतमासु भाषासु अन्यतमा एषा संस्कृत भाषा। विश्वे बहव्यः भाषाः विद्यमानाः सन्ति, व्यवहारे अपि सन्ति, परञ्च तासां सर्वासां विद्यमानानां भाषाणाम् एषा भारतीया प्राचीनतमा भाषा संस्कृत भाषा अन्यतमा अस्ति। बहवीनां भाषाणां संस्कृतीनां च अस्तित्वस्य आधारः अस्ति। इत्युक्ते विश्वे भारते एव न विश्वे अपि याः बहव्यः भाषाः विद्यन्ते अपि च संस्कृतयः विद्यन्ते तासां सर्वासां भाषाणां संस्कृतीनां च यत् अस्तित्वम् अस्ति तस्य अस्तित्वस्य आधारः अस्ति, मूल स्तम्भः अस्ति एषा संस्कृत भाषा। अस्माकं सौभाग्यं यत् वयं भारतदेशे जन्म लब्धवान्। संस्कृतं साम्प्रतं पठन्तः पठितवन्तः केचन अपि च पठिष्यन्ति। भवतां माध्यमेन अस्माकं पूर्वजाः अस्माकं मनीषिणः स्वीयया तपस्यया एतां भाषां सर्वाभ्यः इत्युक्ते सर्वाभ्यः भाषाभ्यः महत्तरां वैज्ञानिक भाषां कृतवन्तः। कथनस्य अभिप्रायो वर्तते एषा भाषा वैज्ञानिकी भाषा अस्ति। किमर्थं वैज्ञानिकी भाषा अस्ति? यतो हि अस्माकं ये पूर्वजाः आसन् ते स्वज्ञानेन स्वीयया तपस्यया अत्र बहु किमपि लिखितवन्तः, बहु किमपि वैज्ञानिकता अत्र वर्तते। अतः ते यत् कृतवन्तः तत्रैव वयं न विरमामः। सा परंपरा अस्माभिः अग्रे नेया इति अभिप्रायः मम। पुनः एषः आनन्दस्य विषयः अस्ति यत् इदानीमेव एका नाटिका प्रस्तुता छात्रैः तत्र संगणकयन्त्रविषये आसीत्। तथैव इदानीम वयं पश्यामः यत् साम्प्रतम् अस्मिन् जगति साम्प्रतं तत्र ज्ञानस्य माध्यमेन संस्कृतम् अधिकाधिकान् जनान् सहजतया प्राप्तुवन् अस्ति। और संगणक यंत्रस्य या भाषा भवति सा भाषा साम्प्रतम् आंग्ल माध्यम अस्ति, परञ्च ये संगणक ज्ञानिनः सन्ति ते वदन्ति संस्कृत भाषा कंप्यूटर इत्युक्ते संगणक यन्त्रस्य कृते सर्वोत्कृष्टा भाषा वर्तते। अतः साम्प्रतं वयं संस्कृतस्य अध्ययनम् अवश्यमेव कुर्मः इति। संस्कृतस्य प्रचार प्रसारयोः कृते उत्तर प्रदेश संस्कृत संस्थानस्य द्वारा क्रियमाणाः प्रयासाः प्रशंसनीयाः वर्तन्ते सन्ति वा। उत्तर प्रदेश संस्कृत संस्थानं साम्प्रतं यत् प्रयासं करोति, संस्थानेन यः प्रयासः क्रियमाणः अस्ति तेन प्रयासेन उत्तर प्रदेशीयाः एव न अपितु भारतीयाः अपि लाभान्विताः भवन्ति।
मम विश्वासः अस्ति यत् अनेन क्रियमाणेन प्रयासेन संस्कृतानुरागीणां सामाजिकानां कर्मकराणाम् अपि च अन्ये ये भारतीयाः सन्ति तेषां सर्वेषां कृते अपि च अन्ये ये अवशिष्टाः सन्ति तेषां सर्वेषाम् अवशिष्ट अन्येषां जनानां विशेषः लाभः भविष्यति। अपि च संस्थानेन क्रियमाणाः प्रयासाः जनेषु विशेषतः इवसु संस्थानं यत् साम्प्रतं कार्यं कुर्वत् अस्ति तेन कार्येण जनाः एव न जनाः तु लाभान्विताः भविष्यन्त्येव, परञ्च अस्माकं या युवा पीढ़ी अस्ति विशेषतः इवसु अस्माकं सांस्कृतिक परंपरां प्रति कांचित् नवां रुचिं नवम उत्साहं च उत्पादयितुं महत्वपूर्णं योगदानं करिष्यति। यतो हि संस्कृत भाषायां बहु किमपि वर्तते, तस्य विवेचनं किञ्चित् अग्रे करिष्यते। संस्कृत भाषा विश्वभाषा अस्ति। विश्वभाषा किमर्थम् उच्यते? यतो हि विद्वांसः वदन्ति, जनाः वदन्ति, भाषा वैज्ञानिकाः वदन्ति, भाषाविद् जनाः वदन्ति यत् भारतीय भाषा एव न प्रायशः विश्वे विद्यमानाः याः भाषाः सन्ति तासां सर्वासां भाषाणां जननी रूपेण तिष्ठति अस्माकं संस्कृत भाषा। विश्वस्य जीवन दर्शनम अत्र अस्ति। विश्वस्य जीवन दर्शनम अत्र अस्ति। संस्कृत भाषा एकात्मतायाः भाषा अस्ति। अनादिकालतः अद्य पर्यन्तं भारतं, नेपालं, भूटानं, वर्मदेशः इत्यादि रूपेण सर्वेषां पूर्वदेशानां यदि एका विशिष्टा संस्कृतिः अस्ति, तासा विशिष्टा संस्कृतिः सर्वसमावेशक संस्कृतिः, एकात्मतायाः संस्कृतिः कमपि पृथक् दूरं न करोति। पंथ आधारेण, पूजा पद्धति आधारेण, ग्रंथ आधारेण जनं दूरं न करोति, परन्तु सर्वं योजयति, सर्वान् योजयति, सर्वान् आह्वयति, एकस्मिन् सूत्रे सर्वान् योजयति, कमपि कदापि दूरे न करोतीति। योजिका संस्कृतिः। एषा संस्कृतिः संस्कृत भाषायाः योगदानम्। यत् सर्वं भवति एतत् सर्वं संस्कृत भाषायाः योगदानम् अस्ति। संस्कृत भाषायां प्रत्येकतावादः नास्ति। संस्कृत भाषायां, संस्कृत साहित्ये सदा सर्वदा नित्यम् अनादिकालतः विश्वं वसुधैव कुटुम्बकम् क्रीडन्तु विश्वमार्यम् आनो भद्राः कृतवो जन्तु विश्वतः इति विश्वधर्मस्य प्रतिपादनं कृतम्। आत्मनः प्रतिकूलानि न समाचरेत् इति एवं सर्वं संस्कृत भाषायां निहितमस्ति। सा संस्कृत भाषा यस्यां संस्कृत भाषायां विश्वधर्मस्य प्रकाशः प्रदर्शितः, तस्य विश्वधर्मस्य प्रकाशेन विश्व शान्तिः साध्या। यदि विश्व शान्तिः साध्या तर्हि तत्र सा विश्व शान्ति प्रतिपादिका संस्कृत भाषा अपेक्षिता। विश्वे
समग्र विश्वे भारतवर्षे एव न अपितु समग्र विश्वे अशान्तिः अस्ति, अशान्तेः वातावरणमस्ति। अस्मिन् अशान्ति वातावरणे पश्यतु भारतीय संस्कृतिः उपदेशं ददाति। भारतीय भाषा संस्कृत भाषायां किं लिखितमस्ति? वसुधैव कुटुम्बकम्। यत् विश्वमस्ति कुटुम्बरूपेण अस्ति, अतः सर्वत्र शान्तिः भवतु। भारतीयाः कदापि क्वचित् प्राचीन कालतः इतिहासं पश्यन्तु, क्वचित् आक्रमणं प्रथमं न कृतवन्तः, कदापि न कृतवन्तः। एषा अस्ति अस्माकं भारतीय संस्कृतिः। भारतीय संस्कृतेः प्रतिपादिका अस्ति संस्कृत भाषा। पुनः यदि वयं पश्यामः, अद्य योगः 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 सर्वत्र प्रचलति, परञ्च यदि तत्र पश्यामः, विचारं कुर्मः, योगः कुतः आगतः, वयं योगं कुतः प्राप्तवन्तः, तर्हि अस्मिन् विषये चिन्तने सति निष्कर्षरूपेण वयं प्राप्नुमः संस्कृतजन्यः योगः योगशास्त्रम्। अद्य यः योगः इति विषयः समग्र विश्वे अस्ति, सः योगः तत् योगशास्त्रं संस्कृतजन्यः अस्ति। प्रधानम् संस्कृतवाङ्मयस्य प्रदानं विश्वे सर्वत्र प्रसृतमस्ति। पातञ्जलि योग सूत्राणि पश्यन्तु कियन्तः सन्ति। पातञ्जलि योग सूत्राणि 195 सन्ति, परन्तु 195 योग सूत्रेषु योगासन प्राणायाम विषयक सूत्राणि कति सन्ति? केवलं 5 सूत्राणि। यत् योग सूत्रमस्ति 195 इत्युक्ते 195 योग सूत्राणि। तेषु सूत्रेषु योगासन प्राणायाम विषयक सूत्राणि केवलं 5 सन्ति, केवलं 5। पंचसूत्राणां पंचयोग सूत्राणां प्रचारं कृत्वा विश्वे सर्वत्र अद्य साम्प्रतं योग प्रचारः अभवत्। इत्युक्ते 21 जून मासे, जून मासस्य यः दिनाङ्कः 21 दिनाङ्कः भवति, इत्युक्ते 21 जून समग्र विश्वे किं स्वीकृतमस्ति? योग दिवस रूपेण केवलं 5 सूत्राणि आधारीकृत्य। बहवः तु तत्र रोजगारं प्राप्तवन्तः। उत्तर प्रदेश संस्कृत संस्थान द्वारा योग विषये बहुकिमपि साम्प्रतं क्रियते। संस्कृतस्य स्कोप नाम अवकाशः, अवसरः कियान् अस्ति। अहं संस्कृतं पठामि, संस्कृतं पठित्वा किं करिष्यामि? मया किं करिष्यते? यतोहि जीवनं धनेन विना न चलति। स्वयं अर्जयतु, समाजः दद्यात्। इत्युक्ते कथनस्य अभिप्रायो वर्तते, जीवनं तु धनेन विना नैव चलति। अतः संस्कृतं पठित्वा किं करिष्यते मया? तर्हि संस्कृतस्य स्कोप, अवकाशः, अवसरः कियान् अस्ति इति चिन्तयन्तु। पश्यन्तु, आयुर्वेदः संस्कृतस्य योगदानम्। आयुर्वेदः यदस्ति तत् संस्कृतस्य योगदानमस्ति। इत्युक्ते संस्कृते निहितमस्ति संस्कृते निहितमस्ति आयुर्वेदशास्त्रम्।
पुनश्च श्रीमद् भगवद गीता, वेदांतम, ध्यानम, यम कमपि ज्ञानं स्वीकरोति तस्य सर्वस्य मूलमस्ति संस्कृत भाषा। अभिप्रायः अस्मिन् जगति यम कमपि ज्ञानं स्वीकरोतु तस्य मूलमस्ति, तस्य आधार स्तंभ रूपेण तिष्ठति संस्कृत भाषा। इत्युक्ते यत् संस्कृते नास्ति अस्मिन् जगति तत् अन्यत्र क्वचिदपि नास्ति। इत्युक्ते सर्वं संस्कृते एव अस्ति। संस्कृतं विहाय अन्यत्र किमपि नास्ति। इदानीं जनाः ट्रांसलेशन अनुवादं पठन्ति, मूलं न पठन्ति। आयुर्वेद शास्त्रमस्ति, श्रीमद्भगवद्गीता अस्ति, रामायणमस्ति, महाभारतमस्ति, योगशास्त्रमस्ति, आयुर्वेदशास्त्रमस्ति, अन्ये अपि ग्रन्थाः विद्यन्ते। परञ्च तत्र मूलं न पठन्ति, ट्रांसलेशन अनुवादं पठन्ति। कारणं जानन्ति, कारणं ते संस्कृतं न जानन्ति। यदि संस्कृतं ते जानीयुः तर्हि किमर्थं न संस्कृतेन शास्त्राणाम् अध्ययनम् अकरिष्यन्ते। यदि वयं विश्वस्य कृते संस्कृतं पाठयामः, इदानीं वस्तुतः संस्कृत विषये विश्वे सर्वत्र बहु उत्साहः अस्ति। केवलम् उत्तर प्रदेशे एव न उत्साहः अस्ति, भारतवर्षे एव उत्साहः अस्ति। एवं नास्ति, अपि तु समग्र विश्वे संस्कृतस्य विषये उत्साहः अस्ति। जनाः अनुवादतः न तृप्ताः, ते मूल ग्रंथं पठितुम् इच्छन्ति। मूल ग्रंथं कः पाठयेत्? यस्य पार्श्वे ज्ञानमस्ति सः एव पाठयितुम् अर्हः। अतः संस्कृतस्य अध्ययनं करोतु। तस्य प्रथमं सोपानमस्ति संभाषण शिबिरम्। न आसीत् कीदृशी व्यवस्था, ऑनलाइन लिखे व्यवस्था न आसीत्। तस्मिन् काले स्थाने स्थाने संस्कृत संभाषण शिबिरस्य आयोजनं भवति स्म। ग्रीष्मावकाशे संस्कृत भारती द्वारापि संस्कृत संभाषण वर्गस्य आयोजनं भवति स्म। आवासीय वर्गः भवति स्म। तत्र जनाः गच्छन्ति स्म, भाटकमपि, पुनश्च तत्रापि शुल्कं देयं भवति स्म। परञ्च इदानीं संस्कृत भाषायाः यत् महत्त्वमस्ति तद् महत्त्वं ज्ञात्वा उत्तर प्रदेश सर्वकार पक्षतः, केंद्र सरकार पक्षतः सर्वविध व्यवस्था कृता वर्तते। उत्तर प्रदेश सरकार द्वारा, सर्वकार द्वारा पश्यन्तु भवन्तः, पूर्णरूपेण निःशुल्क कक्षा वर्तते। भवन्तः केवलम् आवेदनं कारयन्तु, पुनश्च कक्षां प्रति आगच्छन्तु, सानन्देन निःशुल्कं पठन्तु। अतः अग्रे वदामि। अतः इदानीं ते सर्वे संस्कृतं पठितुम् आरब्धवन्तः। किमर्थम् आरब्धवन्तः? अनुवादतः न तृप्ताः ते, मूलग्रन्थं पठितुम् इच्छन्ति। अतः ते सर्वेपि संस्कृतं पठितुम् आरब्धवन्तः। यतो हि यदा संस्कृतं सम्यक् अवगच्छन्ति, संस्कृतं पठन्ति चेत् तेन आधारेण ते मूलग्रन्थं पठितुमपि अर्हन्ति। एवं पुनः संस्कृत भाषायाः अद्य विश्वे अत्यंत वेगेन प्रचारः प्रचलति। संस्कृत भाषायाः यः प्रचारः अस्ति समग्र विश्वे, अस्य
अस्य इत्युक्ते अस्याः भाषायाः प्रचार प्रसारः अत्यन्त वेगेन प्रचलति, यथा बुलेट ट्रेन इत्यादिकम् आगच्छति, यथा वायुयान चलति तथा चलति। इदानीं समाजे संक्रमणम् अभवत्, यथा कोरोना आसीत् सर्वत्र, तथैव इदानीं सर्वत्र। भवान् कोरोना सदृश भवतु, क्षम्यतां यदि अधिकं तथा वदामि, इत्युक्ते 10 जनाः 20 जनाः 50 जनाः क्वचित् वैवाहिक कार्यक्रमः इत्यादिकमस्ति, तत्र गच्छतु, दूरवाणी भवति, दूरवाणी निष्कासयतु, तत्र एवमेवं भवतः सम्पर्के यानि मित्राणि सन्ति तत्र योजयतु, दूरभाषं करोतु, परस्परं संस्कृतेन सम्भाषणं करोतु। ये तत्र उपस्थिताः भवन्तं परितः भविष्यन्ति, ते श्रोष्यन्ति, अहो एषः तु संस्कृतेन सम्भाषते, पुनः भवतः तत्र प्रचारः अपि भविष्यति, भवतः सम्पर्के जनाः ये आगच्छन्ति तान् प्रेरयन्तु। अहो भवान् अपि पठितुम् इच्छति वा? अस्ति एतादृशी व्यवस्था, उत्तर प्रदेश संस्कृत संस्थान द्वारा इदानीम् एतादृशी कक्षा सञ्चाल्यते। भवान् अपि इच्छति चेत् तत्र प्रवेशं कारयतु, भवान् तत्र सम्पर्कं कारयतु। पुनः अस्ति तत्र अनीता भगिनी अस्ति, पूजा वाजपेयी अस्ति, विष्णु पाठक महोदयः अस्ति, मीना कुमारी अस्ति, महेंद्र मिश्र महाभागाः सन्ति, एते सर्वेपि सन्ति, डॉक्टर विनय महोदयः अस्ति, अन्येपि जीवन प्रकाशः अस्ति, अन्येपि बहवः सन्ति तादृशाः। तत्र भवन्तः तस्य ये पठितुम् इच्छन्ति तत्र सम्पर्कं कारयतु। पुनश्च ये पठितुं न इच्छन्ति तथा प्रयासं करोतु, येन तेषां मनसि संस्कृतं प्रति रुचिः उत्पन्ना भवति। रुचिम् उत्पादयतु, सम्प्रेर्य प्रबोध्य तान् संस्कृतं प्रति नयतु। एवम् अहम् अत्र यदा पट्टक्रीडा कन्दुक् पश्यामि, तत्र आगच्छति, अहो मेरी टीम में आ जाए, एवं किमपि वदति, सः उत्थाय शब्दः तत्र गच्छति, एवम् एकः प्रचारः आगच्छति। तथैव भवन्तः अपि इदानीं जनमत अस्ति, यस्य संख्या अधिका भवति तस्यैव प्रभावः भवति। ये संस्कृतज्ञाः सन्ति, संस्कृतज्ञानां यदि संख्या अधिका भवति चेत् सर्वकारः इतोपि सोत्स्यति। अतः तर्हि विश्वे कोटि जनाः योगाभ्यासं कुर्वन्ति। तद् योगाभ्यासस्य सूत्राणि कुत्र विद्यन्ते? योगशास्त्रे विद्यन्ते। अतः योगशास्त्रं पठतु, तत्र योगं कारयतु, धनार्जनमपि करोतु, जीविकोपार्जनमपि भविष्यति, संस्कृतसेवापि भविष्यति। भारतीय ये ग्रन्थाः सन्ति, तेषां ग्रन्थानां तेषु ग्रन्थेषु यत् ज्ञानं विज्ञानं रहस्यमस्ति, तैर्जनाः सम्पृक्ताः अपि भविष्यन्ति एव। पुनः कोटिशः जनाः वेदान्तं पठन्ति, कोटिशः जनाः भगवद्गीतां पठन्ति, तर्हि तेषां सर्वेषां मूलसूत्रमस्ति संस्कृतभाषा। योगशास्त्रस्य मूलसूत्रमस्ति संस्कृतभाषा, विज्ञानस्य अस्ति मूलमस्ति संस्कृतभाषा, आयुर्वेदस्य मूलमस्ति संस्कृतभाषा। अतः संस्कृतभाषायाः अध्ययनं कृत्वा भवन्तः आत्मानम् अन्यानपि नेतुम् उपरि अर्हन्ति। संस्कृत पुनः एकं चिन्तयन्तु, संस्कृत प्राचीन काले सर्वेपि जनाः ये संस्कृतज्ञाः सन्ति, विद्वांसः सन्ति, आचार्याः सन्ति, ते सर्वेपि जानन्ति। शास्त्रे उल्लिखितमपि अस्ति, उल्लेखः अपि मिलति। प्राचीन काले सामान्य जनाः अपि, ये विद्वांसः आसन्, आचार्याः आसन्, पण्डिताः आसन्, ते एव न, अपितु सर्वेपि जनाः संस्कृतेन सम्भाषणं कुर्वन्ति स्म। तथैव एषः यः कालः अस्ति, संस्कृतभाषा पुनः जनसामान्य भाषा भविष्यति, विश्वभाषा भविष्यति। भविष्यत्कालः संस्कृतभाषायां भविष्यति। संस्कृतभाषा माध्यमेन पुनः विश्वबन्धुत्वं साधयामः, विश्वधर्मस्य पुनः स्थापना भविष्यति। तादृशरूपेण संस्कृतभाषायां विशिष्टं योगदानं पात्रं भविष्यति। वयं भाग्यवन्तः, वयम् एतादृशे महति कार्ये सम्पृक्ताः।
महति कार्ये संपृक्ताः संस्कृत भाषायाः माध्यमेन प्राचीन जीवन परंपरायाः दर्शनस्य संस्कृत्याः पुनस्थापना कार्यं वयं कर्तुं शक्नुमः तादृशं महत् कार्यम् अस्माभिः करणीयम् तादृशं महत् कार्यं करणीयं चेत् कथं करणीयम् संस्कृत संभाषण शिबिरं करोतु संस्कृतेन संभाषणं करोतु अन्यान् प्रेरयतु अन्यान् अपि आनयतु तेन अन्यान् अपि आनयतु तेन भवान् प्रचार प्रसारस्य अग्रिम पंक्तौ भविष्यति अस्माकं सर्वेषां किञ्चन उत्तरदायित्वमस्ति अस्यां योजनायां विषये ये न जानन्ति येषां ज्ञानं नास्ति तान् सर्वान् बोधयतु ये भवतां सम्पर्के सन्ति तान् सूचयन्तु सम्बन्धिनः ये सन्ति सम्बन्धिनः अपि सूचयन्तु प्रेरयन्तु प्रयासः तादृशः भवतु यथा येन ते पठनार्थम् आगच्छेयुः यतोहि एतदस्ति देवकार्यम् एतदस्ति राष्ट्रकार्यम् एतदस्ति अस्माकं पूर्वजानां कार्यम् एतदस्ति यदि भारतवर्षं भारतदेशं पुनः भवन्तः विश्व गौरवं प्राप्तयितुम् इच्छन्ति चेत् संस्कृत भाषां प्रति भवन्तः अन्यान् अपि आनयन्तु प्रेरयन्तु अस्मिन् महति राष्ट्रकार्ये देवकार्ये भवन्तः भवन्तु अग्रिमाः ये नामाङ्कनं कारितवन्तः ते सर्वे एकः इतोपि मम पक्षतः निवेदनमस्ति छात्रास्तु क्षम्यताम् यदि यथा शिबिरं भवति अस्माकं तर्हि प्रवेशः भवति तस्य प्रवेशस्य विधिद्वयं भवति विधित्रयं भवति एकं तु भवति सशरीरेण उपस्थितिः एकं भवति शरीरेण भवति मनसा न भवति एकं भवति शरीरेण अपि भवति मनसा अपि भवति यः सशरीरेण भवति मनसा अपि भवति तस्य कृते संस्कृतम् इदं नास्ति तस्य कृते अस्ति संस्कृतं सरलम् यदि मनः अन्यत्र क्वचित् रमते इत्युक्ते विहरति चेत् कदापि संस्कृतं सरलं नैव भविष्यति आवर्षम् आजीवनं भवान् पठति परञ्च मनः न रमते मनः तत्र नास्ति भवान् सशरीरेण अस्ति चेत् कदापि संस्कृतं नैव आगमिष्यति संस्कृतेन सम्भाषणं कर्तुं भवान् अर्हः नैव भविष्यति किमपि आगच्छति भवतः नाम मम नाम सः तु भिन्नविषयः अस्ति परञ्च यदि किमपि वैशिष्ट्यं प्राप्तुम् इच्छति चेत् मनसा शरीरेण भवान् तत्र कक्षायाम् उपस्थितः भवतु अतः अहं चिन्तयामि ह्यः रात्रौ अपि चिन्तितवान् आसम् चिन्तनं कृतं मया यत् छात्रान् तु एतत् विशेषरूपेण निवेदयामि यदा भवन्तः कक्षायां प्रविशति चेत् सशरीरेण तु प्रविशति परञ्च मनसा अपि तत्र भवतु तेनैव संस्कृतम् आगमिष्यति नो चेत् तत्र शिक्षकाणां कश्चन दोषः नैव भविष्यति पुनश्च यदि प्रतिदिनं कक्षां न करोति कोऽपि छात्रः तर्हि तस्य कृते अपि सरलं भवति यथा सोपानानि भवन्ति प्रथमं सोपानं द्वितीयं तृतीयं चतुर्थं पञ्चमम् एवं भवति तदा सः एकमेकं कृत्वा सः छदेः उपरि प्राप्नोति तथैव यदि प्रतिदिनं कोऽपि कालांशं करोति चेदेव सः संस्कृतेन सम्भाषणं कर्तुम् अर्हः भविष्यति इत्युक्ते तस्य मुखे संस्कृतं भविष्यति संस्कृतेन सम्भाषणं कर्तुं सः सक्षमः भविष्यति नो चेत् सः अपि यथा चिन्तयति अहं प्रथम सोपानं विहाय साक्षात् छदेः उपरि गच्छामि एवं कदापि भवितुं नैव अर्हति न अर्हति इति
तेन भवता हानिः भविष्यति। भवतः कृते तु संस्कृतं कठिनं भविष्यत्येव। अन्ये ये इच्छुकाः सन्ति, मनसि प्रीतिः अस्ति, स्नेहः अस्ति, रुचिः अस्ति संस्कृतं प्रति, तान् अपि भवान् बोधयिष्यति यत् संस्कृतं कठिनमस्ति तत्र मा गच्छतु इति। अतः यदि आगच्छति मनसा भवतु, शरीरेण तु भवत्येव, मनसा अपि भवतु, नो चेत् समस्या भविष्यति भवतां कृते, पुनश्च अस्माकं कृते अपि, शिक्षकाणां कृते अपि समस्या भविष्यति। अतः समस्या मा भवतु। प्रतिदिनं कक्षा स्वीकरणीया। पुनश्च भारतीय संस्कृतेः ज्ञानस्य च संवाहिका अस्ति संस्कृत भाषा। एकं विषयम् उपस्थाप्य विरमामि, यतोहि समयः आसीत् 12:15, समयः जातः अस्ति। यथा वयं वदामः भारत मातुः जयतु, भारत माता की जय हो इति। यदि भारत माता अस्ति तर्हि संस्कृतं भारतस्य आत्मा अस्ति। यदि भारतं माता अस्ति, यथा वयं वदामः भारत माता, तर्हि संस्कृतं भारतस्य आत्मा अस्ति। संस्कृतं भारतस्य गौरवमस्ति, संस्कृतं भारतस्य प्रतिष्ठा अस्ति, संस्कृतं भारतीय संस्कृतेः प्रवेशद्वारमस्ति। भारतीया संस्कृतिः वर्तते, यदि तां संस्कृतिं ज्ञातुम् अहम् एव न, भवान् एव न, भवन्तः एव न, विश्वस्य यः कोऽपि भारतीय संस्कृतिं ज्ञातुं सम्यक् यदि अधिगन्तुम् इच्छति चेत् संस्कृत भाषायाः अध्ययनम् आवश्यकं। यतोहि भारतीय संस्कृतेः प्रवेशद्वारमस्ति संस्कृत भाषा। संस्कृतं वेदानां भाषा अस्ति, संस्कृतं पुराणानां भाषा अस्ति, संस्कृतम् उपनिषदां भाषा अस्ति, संस्कृतं रामायणस्य भाषा अस्ति, संस्कृतं महाभारतस्य भाषा अस्ति, संस्कृतं श्रीमद्भगवद्गीतायाः भाषा अस्ति। श्रीमद्भगवद्गीता विश्व पुस्तक रूपेण प्रतिष्ठिता अस्ति। अतः प्रतिष्ठितमस्ति श्रीमद्भगवद्गीता नामकं पुस्तकं। श्रीमद्भागवत महापुराणमपि अस्ति, तस्य महापुराणस्यपि भाषा अस्ति संस्कृतं। पुनश्च संस्कृतम् आयुर्वेदस्य भाषा अस्ति, संस्कृतं संगीतस्य भाषा अस्ति, संस्कृतं खगोल विज्ञानस्य भाषा अस्ति, संस्कृतं ब्रह्माण्डस्य भाषा अस्ति, संस्कृतं देवानां भाषा अस्ति, संस्कृतं ज्ञान विज्ञानस्य भाषा अस्ति, संस्कृतं योगस्य भाषा अस्ति। अतः वयं संस्कृतं पठामः। यदि संस्कृतं भारतस्य आत्मा अस्ति, भारतस्य गौरवमस्ति, भारतस्य प्रतिष्ठा अस्ति, भारतीय संस्कृतेः प्रवेशद्वारमस्ति, वेदानां भाषा अस्ति, पुराणानां भाषा अस्ति, उपनिषदां भाषा अस्ति, रामायणस्य भाषा अस्ति, महाभारतस्य भाषा अस्ति, श्रीमद्भगवद्गीतायाः भाषा अस्ति, एवं प्रकारेण सर्वासां भाषा अस्ति, तर्हि किमर्थं वयं संस्कृतस्य अध्ययनं न कुर्मः, किमर्थं वयं संस्कृतं न पठामः। अतः अस्माकम् उत्तरदायित्वमस्ति यत् वयं संस्कृतं पठित्वा उत्तर प्रदेशे एव न, समग्र भारतवर्षे एव न तादृशं सम्यक् अध्ययनं कृत्वा, शास्त्राणाम् अध्ययनं कृत्वा विश्वेपि संस्कृत भाषायाः प्रचारं प्रसारं कुर्वन्तु। तेन भवतां सम्यक् रूपेण धनार्जनमपि भविष्यति, भारतीय संस्कृतेः प्रचार प्रसारः अपि भविष्यति, पुनश्च राष्ट्रगौरवस्य वृद्धिः अपि भविष्यति। यथा सैनिकाः भवन्ति स्वकार्यं कुर्वन्ति, विद्यालये शिक्षकाः भवन्ति स्वकार्यं कुर्वन्ति, चिकित्सकाः स्वकार्यं कुर्वन्ति, तथैव भवान् अपि स्वकार्यं साधयतु संस्कृतेन। अतः संस्कृतस्य अध्ययनं तु परम आवश्यकमस्ति। अतः भवन्तः सर्वे ध्यानेन पठन्तु, अन्यान् अपि संसूच्य सम्प्रेर्य आनयन्तु, अत्र तेषां प्रवेशं कारयन्तु, सम्यक् ते अध्ययनं कुर्वन्तु। भवतां कृते भवतां सर्वेषां कृते मम पक्षतः हार्दिक्यः शुभकामनाः, मङ्गलकामनाः। एवं अहं चिन्तयामि, कदाचित् मम सौभाग्यमेव आसीत् श्रीमान् डॉक्टर प्रोफेसर धर्मेन्द्र महोदयस्य सुलक्ष्मी अनीता वर्मा महोदया मां संसूच्य अत्र आनीतवती।
तन्निमित्तं तस्याः कृते अपि च भवतां सर्वेषां कृते अहं पुनः धन्यवादं ज्ञापयामि। अनेन सह अहं विरमामि। नमस्कारः, धन्यवादः। धन्यवादाः महोदयानां। भवदीय मार्गदर्शनं वयं पाथेयरूपेण स्वीकृत्य कार्यं करिष्यामः। यथा महोदयेन उक्तं यत् भारत माता अस्ति यदि तर्हि संस्कृतभाषा आत्मा अस्ति। अतः कश्चित् विद्वान् अपि उक्तवान् अस्ति, भारतस्य प्रतिष्ठे द्वे संस्कृतं संस्कृतिस्तथा। एतद्देश प्रसूतस्य सकादग्रजन्मनः स्वंसं चरित्रं शिक्षेरन् पृथिव्यां सर्वमानवान् इति अस्माकं संस्कृतभाषा बोधयति। इदानीं महोदयेन यद् उक्तं तस्य वयं पालनं करिष्यामः। पुनः पुनः महोदयानां बहवः धन्यवादाः। धन्या भारत भूरेशा, धन्यास्माकं परंपरा। समागतेभ्यः धन्यताम् आविष्कर्तुम् अतीव कुशलतया ऑनलाइन संभाषण योजनायाः अस्याः प्रशिक्षकः महेंद्र मिश्र महोदयम् आह्वयामि आगत्य समागतानां धन्यवादं कुर्वन्तु इति। याम्ये सदंगे नगरे तिरम्ये विभूषितांगं विविधैश्च भोगै सद्भक्ति मुक्ति प्रदमीशमेकं श्रीनागनाथं शरणं प्रपद्ये। उत्तर प्रदेश संस्कृत संस्थानेन ऑनलाइन प्रशिक्षण पाठ्यक्रम निर्माण योजनायाः अंगत्वेन संचालितानां प्रथम द्वितीय स्तरीय भाषा शिक्षण कक्षाणां माध्यमेन अत्र प्रेरणा सत्राणि प्रचलन्ति। तस्य अंतर्गते कार्यक्रमे आयोजिते कार्यक्रमे अस्मिन् भवतां सर्वेषामपि अहं स्वागतं करोमि, अभिनन्दनं करोमि च। अद्य अस्माकं महत् सौभाग्यं यत् संस्कृतस्य परमविद्वांसः श्रीमन्तः ओम प्रकाश द्विवेदी महोदयः अत्र समागताः सन्ति। महोदयेन यद् यद् उक्तं तदहम् एकवारं संक्षिप्तरूपेण वदामि। संस्कृतभाषायाः महत्त्वम् अत्र महोदयेन बहु सम्यक् रूपेण स्थापितवान्। महोदयेन उक्तं यत् संस्कृतस्य काव्यम् अत्यन्तं मधुरम्, अत्यन्तं तरुणम् अस्ति। संस्कृतभाषा अत्यन्त बोधगम्या भाषा अस्ति। अनेन एव यदि वयं संस्कृतेन संभाषणं कुर्मः, संस्कृतेन आचरणं कुर्मः, संस्कृतेन चिन्तनं कुर्मः, तर्हि अस्माकं बुद्धेः एकात्मकता अपि वर्धिता भवति। भारतीय संस्कृतेः प्रतिपादिका अस्ति संस्कृतभाषा। यथा महोदयेन उक्तं पतञ्जलि यत् सूत्राणि सन्ति अथवा योगसूत्राणि सन्ति वा काव्यसूत्राणि सन्ति, खगोलविज्ञानमस्ति, यत्र कुत्रापि साहित्यमस्ति, यत्र कुत्रापि विज्ञानमस्ति, तत्र संस्कृतभाषा एव समागता अस्ति। आयुर्वेदस्य भाषा संस्कृतभाषा अस्ति। वेदान्ताः अपि संस्कृतभाषायाम् एव सन्ति। संस्कृतभाषा न केवलं भाषा, एषा भारतस्य आत्मा अस्ति, भारतस्य गौरवमस्ति, भारतस्य प्रतिष्ठा अस्ति। संस्कृतभाषा भारतीय संस्कृतेः प्रवेशद्वारम् इति महोदयेन अत्र प्रतिपादितम्। सत्रस्य प्रेरणादायकेभ्यः अस्मत् संरक्षकेभ्यः माननीय निदेशक वर्येभ्यः श्री विनय श्रीवास्तव महोदयेभ्यः अहं धन्यवादं विज्ञापयामि। संस्थानेन संचालितायाः समग्र संभाषण योजनायाः यः परिवेक्षकं करोति तस्मै योजना सर्वेक्षिकाय श्रीमन्तः भगवान सिंह चौहान वर्याय अपि हार्दं धन्यवादं वितरणोम्यहम्। समग्रे प्रशिक्षणे येषां नेतृत्वे सम्पाद्यते तादृशः प्रशिक्षण प्रमुखेभ्यः श्रीमन्तः सुधिष्ठकुमार मिश्र महाभागेभ्यः अपि हार्दं धन्यवादं वितरणोम्यहम्।
अस्माकं योजनायां समन्वय कार्यं, कक्षा प्रबन्धन कार्यं, शिक्षक प्रबन्धन कार्यं च निरन्तरं निरतेभ्यः प्रशिक्षण समन्वयकेभ्यः श्रीमन्तः धीरज मैठाणी वर्यः, दिव्यरंजन महाभागः अथ च सुश्री राधा शर्मा भगिनी इति एतेभ्यः अपि अहं धन्यवादं विज्ञापयामि। कार्यक्रमे मंगलाचरणं, गीतिका, प्रतिभा प्रदर्शनं, श्लोकवाचनं, संवादकथनं, अनुभव प्रदर्शनम् इति एतेषु ये भागग्रहणं कृतवन्तः तेभ्यः शिक्षार्थिभ्यः, अन्येभ्यः उपस्थितेभ्यः, योजनायाः अस्याः प्राणभूतेभ्यः शिक्षार्थिभ्यः, अन्य सामाजिकेभ्यः च हार्दं धन्यवादं विज्ञापयामि। पौनः पुण्येन पुनरेकवारं सर्वेभ्यः सादरं नमस्कारः, धन्यवादाः। जयतु संस्कृतं, जयतु भारतं, लसतु संस्कृतं चिरं, गृहे गृहे च पुनरपि सादरं नमस्कारः। धन्यवादाः। यः सर्वेषां कृते धन्यवादं कृतवान् तस्य कृते अपि अहं धन्यवादं व्यवहरामि। कार्यक्रमः सम्पूर्णतां याति। सत्रमिदं भवतां समागतानां प्रतिभागिनां सहभागितया, ज्येष्ठानां मार्गदर्शनेन, प्रशिक्षक बान्धवानां सहयोगेन च सम्पन्नम्। तावत् शान्तिमन्त्राय अहं रेशम दुबे भगिनीम् आह्वयामि, अत्र आगत्य शान्तिमन्त्रं कुर्वन्तु इति। रेशम दुबे भगिनी। नमो नमः महोदय, सर्वेभ्यो नमो नमः। नगरे नगरे ग्रामे ग्रामे विलसतु संस्कृतिवाणी, सदने सदने जन जन वदने जयतु चिरं कल्याणी। सत्यशील सौंदर्य समीरा, ज्ञान जलागति सारा, कल कल छल छल प्रहवतु दिशि दिशि, पावन संस्कृति धारा। ओम सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शांति शांति शांति।